श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रींकार हेमवद्गंगायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कंदं 4 अध्यायं 5 नरनारायणर्तवम्। ओं नमः चंडिकायै व्यासोवाच अथ किं बहुनोक्तेन संसारेऽस्मिन् नृपोत्तम धर्मात्मा द्रोहबुद्धिस्तु कश्चित् भवति कर्हिचित् रागद्वेषावृतं विश्वं सर्वं स्थावरजङ्गमम् आद्ये युगेऽपि राजेन्द्र किमद्य कलिदूषिते देवासेर्व्याश्च सद्रोहाचलकर्मरता सदा मानुषाणां तिरश्चां का वार्ता नृपगण्यते द्रोहपरे द्रोहपरो न भवेदिति समानता अद्रोहिणी तथा शान्ते विद्वेषस्कलता स्मृता यः कश्चित्तापसो शान्तो जपध्यानपरायणः भवेत् तस्य जपे विघ्नकर्ता वै मघवा परं सतां सत्ययुगं साक्षात् सर्वदैव सतां कलिः मध्यमो मध्यमानां तु क्रियायोग्यौ युगे स्मृतौ कश्चित् कदाचित् भवति सत्यधर्मानुवर्तकः अन्यतान्ययुगानां वै सर्वे धर्मपरायणाः वासनाकारणं राजन् सर्वत्र धर्मसंस्थितौ तस्यां वै मलिनायां तु धर्मो मलिनो भवेत् मलिना वासना सत्यं विनाशायेति सर्वथा ब्रह्मणो हृदयाजातः पुत्रो धर्म इति स्मृतः ब्राह्मणः सत्यसम्पन्नो विवाह विधिना सम्यक् मुनिना गृहधर्मिणा तस्य जीजनयत् पुत्रान् धर्मसत्यवतां वरः ह्रीं कृष्णं नरं चैव तथा नारायणं नृप योगाभ्यासरतो नित्यं हरिकृष्णो बभूवः नरनारायणौ चैव चेरतुस्तप उत्तमं प्रालेयात्रिं समागत्य धीर्थे बद्रिकाश्रमे तपस्विषु दुरीणौ तौ पुराणौ मुनिसत्तमौ कृणान्तौ तत्परं ब्रह्म गंगाया विपुले तटे हरेरंशौ स्थितौ तत्र नरनारायणा वृषि पूर्णं वर्षसहस्रं तु चक्राते तप उत्तमं तापितं च जगत्सर्वं तपसा सचराचरं नरनारायणा चिन्ताविष्टसहस्राक्षो मनसा समकल्पयत् किं कर्तव्यं धर्मपुत्रौ तापसौ ध्यानसंयुधौ सिद्धार्थौ सुभृशं श्रेष्ठ मासनं मे गृहीष्यतः विघ्नः कथं प्रकर्तव्यः तपो येन भवेन्न हि उत्पद्य कामं क्रोधं च लोपं वाप्यति दारुणम् उत्तिष्ठ सहस्राक्षः समारुह्य गजोत्तमं विघ्नकामस्तु तरसा जगाम गन्धमादनं गत्वा तत्राश्रमे पुण्ये तावपश्यच्छतक्रतुः तपसा दीप्तदेहौ तु भास्कराविव चोदितौ ब्रह्मविष्णु किमेतौ वै प्रकटौ वा विभावसु धर्मपुत्र वृषीयेतो तपसा किं करिष्यतः किं वा कार्यं महाभागौ ब्रूतं धर्मसुतौ किल ददामि वां वरं श्रेष्ठं धातुं यातोऽस्म्यहं ऋषि अधेयम् अपि दास्यामि दुष्टोऽस्मि तपसा किल व्यासोवाच एवं पुनः पुनः शक्रः तावुवाच पुरस्थितः नो चतुस्ताव ऋषि ध्यान संस्थितौ दृढचेतसौ ततो वै मोहिनीं मायां चकार पयदां वृषः वृकान् सिंहां च व्याघ्रां च समुत्पात्य विभीषयत् वर्षं वादं तथा वन्यं समुत्पात्य पुनः पुनः भीषयामास तौ शक्रो मायां कृत्वा विमोहिनीं पयतोऽपि वशं नीतौ न तौ धर्मसुतौ मुनि नर व्याघ्रसिंहादिभिक्रान्तौ चलितौ नाश्रमात् स्वकात् न तत्तयोर्ध्यानभङ्गं वै कर्तुं कोऽपि क्षमो भवत् इन्द्रोऽपि सदनं गत्वा चिन्तयामास दुःखितः चलितौ भयलोपाभ्यां नेमौ मुनिवरोत्तमौ चिन्तयन्तौ महाविद्यामादिशक्तिं सनातनीम् ईश्वरीं सर्वलोकानां परां प्रकृतिमद्भुतां ध्यायतां कक्षमो लोके बहुमाया विदप्युतः
यन्मूला सकला माया देवासुरकृता किल ते कथं पातितं शक्ता ध्यायन्ति गतकल्मषाः वाग्बीजं कामबीजं च मायाबीजं तथैव च चित्ते यस्य भवेतं तु पातितं कोऽपि कर्तुं कामवसन्तौ तु समाहूय ब्रवीत् वचः मनोभववसन्तेन रत्या युक्तो व्रजादुनाम् अप्सरोऽपि समायुक्तः तरसा गन्धमादनं नरनारायणौ तत्र पुराणवृषिसत्तमौ कुरुतस्तप एकान्ते स्थितो बद्रिकाश्रमे गत्वा तत्र समीपे तु तयोर्मन्मदमार्गणैः चित्तं कामातुरं कार्यं कुरु कार्यं ममाधुना मोहयित्योच्चाडयित्वा विशिखैस्ताडयाशु च वशी कुरु महाभाग मुनि धर्मसुतावपि को ह्यस्मिन् सर्वसंसारे देवो दैत्योतमानवः यत्ते बाणवशं प्राप्तो न याति पृषदाडितः ब्रह्माहं गिरिजानाथः गणनाकानयो कामत्वद्बाणानां पराक्रमे वाराङ्गना गणोऽयं ते सहायार्थं मयेरितः आगमिष्यति तत्रैव रम्भादीनां मनोरमः एकातिलोत्तमारम्भ कार्यं साधयितुं क्षमा त्वमेवैकक्षमं कामं मिलितैकस्तु संशयः कुरु कार्यं महाभाग ददामि तव वाञ्छितं प्रलोपितौ मयात्यर्थं वरदानै तपस्विनौ स्थानान्नच्चलितौ शान्तौ वृथा मे कतश्रमः तथा वै मायया कृत्वा बीजितो तपसो भृशं तथापि नोतितौ स्थानात् देहरक्षापरौ न तौ व्यासोवाच इति तस्य वच श्रुत्वा शक्रं प्राह विष्णुं महेशं वा ब्रह्माण्डं वा दिवाकरं ध्यायन्तौ तौ तदास्माकं भवितारौ वशौ मुनि देवी भक्तं वशीकर्तुं नाहं शक्तः कथञ्चन कामराजमहाबीजं चिन्तयन्तं मनस्यलं तां देवीं चेन्महाशक्तिं संशरितौ भक्तिभावतः न तदा मम बाणानां कोचरौ तापसौ किल इन्द्रौ वाच गच्छ त्वं च महाभाग सर्वैस्तत्र समुद्युतैः कार्यं ममाति दुःसाध्यं कर्ता हितमनुत्तमं व्यासोवाच इति तेन समादिष्टा ययुः सर्वे समुद्युताः यत्र तौ धर्मपुत्रौ द्वौ धेपादे दुष्करं गतः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां चतुर्थस्कन्धे नरनारायणकथावर्णनं नाम पञ्चमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।